नमः शिवाय, ओम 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 नमः शिवाय नमः। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं। सभी बोले। उर्वारुकमिव बन्धना मृत्योर्मोक्षीयमामृता। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकमिव बन्धना मृत्योर्मोक्षीयमामृता। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता। ॐ नमस्ते रुद्रां नमया उतोदारिशवे नमः बाहुभ्यामुदते नमः। ॐ या ते रुद्रासं शिवा तनुर्घोरा पापकासिनी दयानस्तन्वासन्तमगिरिसन्ताभिचाकसि। ॐ यां गिरिसन्दं हस्ते विवरस्तवे सर्वां गिरित्रां तां कुरु मायिसिं पुरुषं जगता शिवेन वशातां गिरिक्षा सा वदामसि यथा ना सर्वविपत्मसमना असता। ॐ अत्यवोचत दिवक्ता व्रतमो दिव्यो विसका। ॐ अहिंस सर्वाभ्यश्च सर्वाश्च धातु। ॐ यातु धान्योदराजि परासुवा असो यस्ताम्रो अरुणो उतो बभ्रो सुमंगला एचेन रुद्रा अवितो श्रिता सहस्रो वैसायेडिर्मये असो यस्मति अनिर्यो विलोहिता उदयन गोपामृसन्नदार्यासरिष्णो नडयादिना। नमो हस्तो नीलग्रीवा सहस्राक्षाय मेडुषे यतो या अस्य सत्त्वानो अहं देव्यौ करं नमः। ओम श्री प्रमुच्य धनमस्तु वियोज्याम। ओम श्री हस्ते हस्ता ईसवा वराता भगोवप विजम धनो कवर्दिनो विशल्यो बाणवाम उदानसन्नस्य ईश्वा अवरस्य निसगधि। ओम याते हितिर्मिष्टुटमम। ओम हस्ते विभूते धनो। ओम ते दयास्मान् विक्षु क्षमा परिभुजा। ओम परिते धन मनो हितिरस्मान् विरक्तो विश्वता अथो यस्त्वारेस्मिन्निगेतमा औत्यादृष्टा शस्त्राक्षा सतेषु निरस्य शल्यानां मुखो सिमनो शिवो शिवो नास्मना भवा नमस्ता अल्तनाय श्री विष्णवे वाभ्यामुदते नमो बाहुभ्यां तौ धनवने। ओम महानमुत्तम मानो अर्भकं मानो उचितं माना उचितं मानो वदीपीतरं मोदरं मातरं प्रियस्तन्वो रुद्राणिसा मानस्तुकेतने मानुषायसि। ओम श्री गोसु अवशेषुरिषा मानो विराट रुद्रा वामिनो वदिर हर विस्वन्तं शतमित्तं भवामहे नमः। ओम हरि ओम तत्पुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात्। हरि ओम महाशक्ति च विद्महे महादेवी च धीमहि तन्नो श्री दुर्गा प्रचोदयात्। हरि ओम तत्पुरुषाय महादेवाय च विद्महे श्री पार्वती धीमहि तन्नो श्री पार्वती पुत्र श्री तन्नो गणेश प्रचोदयात्। ओम श्री तत्पुरुषाय विद्महे श्री महादेवाय च धीमहि श्री पार्वती देवाय पुत्रादिव धीमहि श्री कार्तिक देवताभ्यो नमः। प्रार्थना पूर्वकं नमस्कारां समर्पयामि। ओम नमः शिवाय, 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 ओम नमः शिवाय। ओम जो शांति अंतरिक्षा शांति पृथ्वी शांतिरापः शांतिरोगदया शांति वनस्पतया शांति शांति विश्वे वा शांति सामा शांतिरेधि शांति। ओम शांति शांति शांति। श्री सदा साम शिवाय नमः। प्रार्थना पूर्वकं नमस्कारणं समर्पयामि। बोले श्री श्याम सुंदर भगवान की जय। नमः पार्वती पतये हर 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 महादेव शंभु। बोले शंकर।